नमस्ते प्रियप्रेक्षकाः। अत्र अस्माकं चर्चाविषयः त्रिग्रहयोगमधिकृत्य एव। अत्र त्रिग्रहयोगे केन्द्रग्रहाः सूर्यः, चन्द्रः, शनिश्च। अत्र सूर्यचन्द्रशनीश्वराणां त्रिग्रहयोगे जातः नरः कीदृशः भवति इत्येव अस्मिन् पद्यात् अवगन्तुं शक्यते। आदावहं श्लोकं पठामि। कामविवादे कुशलो मूर्खः परतन्त्रगो दरिद्रश्च सूर्यनिशाकररविजैः एकस्थैर्जायते मनुजः। मनुजः इत्यस्य नरः मनुष्यः इत्यर्थः। एकस्थैः एके तिष्ठति इति एकस्थः। तैः एकभावे स्थितैः तैः सूर्यचन्द्रशनैः नरः कीदृशः भवति? सः नरः ईदृशरीत्या भविष्यतीति कल्याणवर्मा अत्र सूचयति। सः कामविवादे कुशलः भवति। सः कामसम्बन्धिनि विषये अथवा कामशास्त्रसम्बन्धिवाग्वादविषये च सः कुशलः, निपुणः, समर्थः भवति इत्यर्थः। सः मूर्खः भवति। मूर्खः इत्यस्य षडः अथवा असूत्रधारः इत्यर्थः। सः परतन्त्रः भवति। परतन्त्रः इत्यस्य सः अन्येषाम् अधीने वसति इत्यर्थः। स्वस्य व्यक्तिप्रभावम् अस्य जनस्य नास्ति, अतः एव परेषाम् अधीने एव सः जीवन् एव वर्तते इत्यर्थः। सः दरिद्रश्च भवति। अत्र अस्य वित्तावस्था अत्यन्तं दयनीयरीत्या एव वर्तते। सः दरिद्रः भवति, सः अकिञ्चनः भवति इत्यर्थः। अत्र त्रिग्रहयोगे सुफलं न पश्यति, दुष्फलमेव अनेन योगेन एषः योगकारः मनुष्यः स्वस्य जन्मनि अनुभवति इत्यर्थः। धन्यवादः।